गोपाल सहस्त्र नाम प्रयोग। पहले पवित्रीकरण करें। ओम अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा यः स्मरेत् पुंडरीकाक्षं सबाह्याभ्यंतर शुचिः सर्वं सुचरस्तु पुंडरीकाक्ष प्रणतु पुंडरीकाक्षाय नमः। 3 बार जल पिएं। ओम केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः। हाथ धो लीजिए। हस्त प्रक्षालनम। गणेश जी का ध्यान कीजिए। विनायकं गुरुं मानुं ब्रह्म विष्णु महेश्वरान सरस्वतीं प्रणम्यादौ सर्वकार्यार्थ सिद्धये। संकल्प लीजिए। हाथ में जल लेंगे। ओम श्री विष्णु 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 श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्य अद्य श्री ब्रह्मणोन्नी द्वितीय प्रार्धे श्री श्वेतवाराहकल्पे वैवस्वत मन्वन्तरे अष्टाविंशततमे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशे मध्य प्रदेशे ग्वालियर मंडले अस्मिन् गृहे अस्मिन् संस्थाने बौद्धावतारी यथानाम संवत्सरे अशीति उत्तर 200तमे वर्षे रवि दक्षिणायने यथायथम ऋतु मास पक्ष तिथि नक्षत्र योग कर्ण बार लग्न मुहूर्त वर्तमाने एवं ग्रह गुण गण विशेषण विशिष्टायाम शोभ पुण्यतिथौ अमुक गोत्राः अपना गोत्र बोलिए। अमुक नामाहम नाम बोलिए। सपरिवारोहम मम आत्मनः श्रुति स्मृति पुराणोक्त फल प्राप्त्यर्थम संकल्पित मनोभीष्ट कामना सिद्ध्यर्थम, जो कामना मन में है उसके लिए श्री गोपाल देवता प्रीत्यर्थम गोपाल सहस्त्रनाम स्तोत्र पाठ हम करिष्ये। अब मानस पूजा करना है। ओम हाथ जोड़ते रहिए, मन में सोचिए। ओम लम पृथिव्यात्मकं गंधम परिकल्पयामि। ओम हम आकाशात्मकं पुष्पं परिकल्पयामि। ओम यम वायव्यात्मकं धूपं परिकल्पयामि। ओम रम वन्यात्मकं दीपं दर्शयामि। ओम बम अमृतात्मकं नैवेद्यं निवेदयामि। ओम सौम सर्वात्मकं सर्वोपचारं समर्पयामि। ओम श्री परमात्मने नमः। श्री गोपाल सहस्त्रनाम स्तोत्र। पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शङ्करं ब्रह्माण्डाग्रनाथस्त्वं षष्ठिशृङ्गारकारकः त्वमेव पूज्यसे लोकैर्ब्रह्मविष्णुसुरादिभिः नित्यं पठति देवेश कस्य स्तोत्रं महेश्वरः। आश्चर्यमिदमत्यन्तं जायते मम शङ्कर तत्प्राणेश महाप्राज्ञ संशयं छिन्दि श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरान्ये स्त्रीस्वभावान् महादेवी पुनस्तं परिप्रक्षसि गोपनीयं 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 प्रतः दत्ते च सिद्धहानिः स्यात् तस्माद्यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्यं तुरंगम जागतकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये। योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दनः संसारसागरोत्तारकारणाय सदाननां श्रीरङ्गादिकरूपेण तैलोक्यं व्यापतिष्ठति। ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृंदावन विहाराय गोपालं रूपमुद्वहन् मुरलीवादनादारी राधायै प्रीतिमावहन् अंशासेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्धतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यार्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरली वेदरे चगा तया सार्धं भजः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्जलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनं गौरतेजो विनायस्तु श्यामतेजः समर्चयेत् जपेद्वा ध्यायते वापि स भवेत् पातकी शिवे स ब्रह्माः सुरापि च स्वर्णस्थै च पंचमः एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी तस्माज्ज्योतिरभूद्वेधा दादा माधवरूपकं तस्मादिदं महादेवी गोपालेनैव भासितं दुर्वाससो मनोर्मोहे कार्तिक्यां रासमण्डले ततः पृष्ठवती राधा सन्देहं वेदमात्मनः निरञ्जनात् समुत्पन्नं मयाधीतं जगन्मयी श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं बिरला वैष्णवस्तथा कलौ जानन्ति देवेशी गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्बिकाय सुरेश्वरी ब्रह्मत्यामवाप्नोति तस्माद्यत्नेन गोपयेत्। ओम
अस्य श्री गोपाल सहस्रनाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं माया शक्तिः चंद्रकीलकम श्री कृष्णचंद्र भक्ति रूप फल प्राप्त श्री गोपाल सहस्रनाम जपे विनियोगः। दूसरा विनियोग भी कर सकते हैं। ओम ऐं क्लीं बीजम श्रीं ह्रीं शक्ति श्री वृंदावन निवासः कीलकम श्री राधा प्रियम परम ब्रह्मेति मंत्र धर्मादि चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। न्यास करेंगे। ओम क्लाम अंगुष्ठाभ्याम नमः। ओम क्लीं तर्जनीभ्यां नमः। ओम क्लूं मध्यमाभ्यां नमः। ओम क्लैं अनामिकाभ्यां नमः। ओम क्लौं कनिष्ठकाभ्यां नमः। ओम क्लः कर्तृकपृष्ठाभ्यां नमः। ओम क्लां हृदयाय नमः। ओम क्लीं शिरसे स्वाहा। ओम क्लूं शिखायै वषड। ओम क्लैं कवचाय हुम। ओम क्लौं नेत्रत्रयाय वौषड। ओम कलहस्त्राय फटो। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपाश्रीपरिवेष्टितो विजयते गोपालचूडामणिः पुल्लेन्दीवरकान्तिबिन्दुवदनं वरहावतं सप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। अतः श्री गोपाल सहस्रनाम स्तोत्र। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः श्री गोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो विमहकूः भर्ता हर्ता वारः मूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरीप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपत्रगोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनभ्रप्रतः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीवर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः बालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दम ममर्दनः सहस्राक्षपुरी वेत्ता महामारी विनाशनः शिवः शिवतमो वेत्ता बलारात्यप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारतिः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः पतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्मसनातनः रेवतीरमणो रामश्चञ्चलश्चारुलोचनः रामायणशरीरोऽयं रामी रामः श्रियपतिः सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः राधाराधितो राधी राधाचित्तप्रमोदकः राधारति सुखोपेदो राधामोहन तत्परः राधावशीकरो हृदय राधा हृदयाम्बोषट्पदः राधालिङ्गन सम्मोहो राधानर्तनकौतुकः राधा संज्ञा संप्रीति राधा कामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डको दण्डभञ्जनः रामो दाशरथिः रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलीहाली हेली हलधरप्रियः राधामुखाम्बज मार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिण्यो जरासन्दवदो मलः नागो नवाम्बो विरुदो वीरहावरदो बली गोपतो विजयी विद्वान् शिवविष्टः सनातनः परशुरामवचोग्राही वरग्राही सृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिविघातकः द्वारकावासतत्त्वज्ञो हुतासनप्रप्रदः यमुनावेगसङ्गारी नीलाम्बरधरप्रभुः विभुः सरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वमनारूहः
यशोदानन्दनः कर्ता यमुलार्जन्मुक्तितः उलूखली महामानी दामबद्धा वही समी भक्तानुकारी भगवान केशवो चलधारकः केशियः मधुआ मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विरोधी भगवान कंसमृत्युर्महामखी अश्वमेधो भाजपेदो गोमेधो नरवेदवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकासो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमलावृतधारी च कमलावः पुरन्दरः महामायी महोत्कटः तारकारिः स्वत्राता मारीचक्षोभकारकः विश्वामित्रप्रियोदान्तो रामो राजीवलोचनः लङ्कादिवक्कुलध्वंसी विभीषणभरप्रदः सीतानन्दकरो रामो वीरो वारिधिवन्दनः करदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिकूलः केसी कंसवदोमरः माधवो मधुआ माध्वी माध्वीको माधवो मधुः मुज्जाड्वीगाः मनोधेनुकारणधरात्मजः बंसीवटविहारी च गोवर्धनवराश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्काः प्रणावर्तकथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधावदनाब्ज मधुव्रतः गोपीरञ्जनदेवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुवः कामः कामार्यभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो भग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मद्रोहिभूषितः गणानां त्राणकर्ता च गणेशो ग्रहीलो ग्रही गणाश्रयो गणाध्यक्ष क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरीः भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूर्णमदोद्धामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी मनजो जयः फाल्गुनः फाल्गुनसो विरावदवदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूसुरो भामो भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्तादित्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदामशोभाढ्यो जालन्धरविनाशनः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावन्निश्च वाडवो वडवानलः यतिदर्विनाशी च गरुणो गरुणाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लताकुल्मश्च गोपतिः गङ्गा च यमुनारूपो गोदावेत्रपति तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वांगी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशधरो लोको विलोको मोनासनः रवो रावो बालो बालबलाकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषाकपिः कालः काली दमनकारकः कुब्जा भागवतो वीरो रजकच्छयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्पपाग्नः परमेष्टि पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफलालयः कामः श्यामः स्वकः श्रीधः श्रीपतिः श्रीनदिः कृतिः हरिर्हरो नरो नारो नतमीषु प्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुनाश्रयः साधुर्मधुर्विदुर्धाता भ्राता क्रूरप्रायणः प्रलम्बी च हयग्रीवो बानरार्यवनाश्रयः वनम्बनये वनाध्यक्षो महावन्द्यो महामुनिः शमन्तकमणिप्राज्ञो विघ्नो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धन्य सुमुखप्रियः वर्धितो वर्धको वृद्धो वृन्दारक जनप्रियः गोपालरमणीवर्ता साम्बकुष्ठविनाशनः रुक्मिणीहरणः प्रेम प्रेमी चन्द्रावलीपतिः कर्ता विष्णुवर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो मामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो धीराणामुद्धारकरणक्षमः कृष्णः कमलपत्राक्ष कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादरकः किली बिली हिली गिली गोली गोलो गोलालयो गुली गुग्गली बारकी साखी वटः पिपलः कृति बलिक्षाः कालहर्ता च यशोदायस एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः
सहस्रांशुर्महावानुर्वीरबाहुर्महोदधिः समुद्रोब्धे कुमारः पारावारः सत्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कमलासतरो रामो रामायणप्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भावी भयापः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिलोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादर्यमनो यामी याम विधायकः पंसुली पांसुली पांसुः पाण्डुर्जनवल्लभः ललिताचन्द्रकामाली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभु मणिर्दिनमणिश्चैव केदारो बदराश्रयः बद्रीवनसम्प्रीतो व्यासः सत्यवती सुतः अमरारिणी हन्ता च सुधा सिन्धुर्विदुदयः चन्द्रो रविः शिवाशूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधः श्रीदेवो देवकी सुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परमधाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदविद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो अनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः छलावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः शङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीभूतसन्निवः कलाक्षयस्य सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीतासना प्रभुः पुराणपुरुषः श्रेष्ठः सङ्गपाणिः सुविक्रमः अनिरुद्धश्चक्रतः सारङ्गपाणिश्चन्द्रभुजः गदाधरः सुरार्तिग्नो गोविन्दो नन्दकायुधः वृन्दावनचरः सौरन्वेणुवाद्यविशारदः तृणावतान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी वकासुरविनाशनः हेनकासुरसंघातः पूतनानिर्केसरी पितामहो गुरुसाक्षी प्रत्यगात्मा सदाशिवः अप्रमेय प्रभु प्राज्ञो प्रत्यक्ष स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो देविज्ञो देवता गुरुः क्षीराब्धिशयनो दाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीरपतिरमे आत्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचरित्रकीर्तनः कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रह मध्यस्ततमो मुकोपो गोपिका परिवेष्टितः उल्लारविन्दनशाणुरन्ध्रनिषूदनः दीवरदलश्यामो वरीवरावतंसकः मुरलीनिर्दालादो दिव्यमाल्याम्बराश्रयः सुखपोलियुगः शुभ्रोर्युगलः सुललाटकः कब्बग्रीवो विशालाक्षो लक्ष्मीवारसो लक्षणः वीरवश्चाचतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलग्रहितः शुद्धो दुष्टशत्रुनिवर्णः क्रीटकुण्डलधरः कटकाङ्गदपण्डितः रुद्रकाभरणोपेतः कटिसूत्रविराजितः वज्ररञ्जितपदः सर्वाभरणभूषितः विधस्थपादेगलो दिव्यमङ्गलविग्रहः गोपिकानन्दः पूर्णचन्द्रनिवारणः समस्तजनानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामनमतवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणं षष्ठीसंरक्षणोपाय क्रूरासुरविभञ्जनः नरकाहरी च मुरारिर्वैर्निमर्दनः आदित्यप्रियो दैत्यवीकस्येन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवन्तवती प्रियः मित्रविन्दानागानजति लक्ष्मणा समुपासितः सुधाकरकुले जातोऽनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासुरसुतारातो लीलामानुषविग्रहः सहस्रषोडशस्त्रीसो भोगमोक्षैकदायकः वेदान्तविद्यासंवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणं गंभीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसङ्गः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः
भक्तिवश्योकुलातीतः सर्वैश्वर्यप्रदायकः नवघोषसुतद्वेषी बाणबाहु विकण्डनः भीष्मविभक्तिवृद्धो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थसिन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्रेन्द्रावर्जो वामनो बलिवन्दनः गजेन्द्रवर्धः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशैलो वैन्यतीरथो जयि अभ्यातबलेश्वरसम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रगो ज्ञानदायकः योगरत्नगजावासो योगमायासमन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहसान्तरसंधितः देहद्रेवरः प्राणः साक्षी चितः साधकः सूक्ष्मः सर्वतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञः शान्तो दान्तो गत्क्लवः श्रीनिवासः सदानन्दो विश्वमूर्ति महाप्रभुः सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपात् समस्तभुवराधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्री नित्यमङ्गलः विवार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलशान्तविग्रहः गोपाङ्गनावृतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादनतः श्रेष्ठो देवानामितकारकः बालक्रीडासक्तो नवनीतस्य तस्करः गोपालकामरीजारश्चौरजारशिखामणिः परज्योतिः पराकाशः परावासः परस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रशेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदवरो भक्तानां प्रीतिदायकः भक्तादीनवरः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्तागौकनिकन्तनः अपार करुणा सिद्धुर्भगवान् भक्तत्तत्परः। ओम श्री सम्बोधत्रे पार्वती सुर संवादे गोपाल सहस्रनाम स्तोत्रम परब्रह्म परमेश्वर अर्पणमस्तु। महात्म्यम इति श्री राधिकानाथ सहस्रम नाम कीर्तनम स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं वैश्वानां प्रियंकरं महारोगनिवारणं ब्रह्मत्यासुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणं परदेशसमन्वितं मानसं वाचिकं कायं यत्पापं पापसम्भवं सहस्रनाम पठना सर्वं नश्यति तत्क्षणात् महादारिद्र्युक्तो यो वैष्णवो विष्णुभक्तिमान् कार्तिक्यां सम्पठेदात्रौ शतमष्टोत्तरं प्रभात् सपीताम्बरधरो धीमान् सुगन्धपुष्पचन्दनैः पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च राधाध्यानाङ्कितो धीरो वनमाला विभूषितः शतमष्टोत्तरं देवी पठेन्नाम सहस्रकं तुलसीमालया युक्तो वैष्णवो भक्तितत्परः रविवारे च शुक्ले च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः यः पठिद्वैष्णवो नित्यं स याति हरिमन्दिरं कृष्णेनोक्तं राधिकायै मयि प्रोक्तं पुरासेवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं मया त्वयि वरारोहे प्रोक्तमेतत् दुर्लभं गोपनीयं प्रियत्वेन न प्रकाश्यं कथञ्चन शठाय पापने चैव लम्पटाय विशेषतः न दातव्यं कदाचन ध्यं शिष्याय शान्ताय विष्णुभक्तिरताय च गोदान ब्रह्मज्ञानदेवाच पेशतस्य च अश्वमेधसहस्रस्य फलं पाठेत् भवेत् ध्रुवम् एकादश्यां स्नात्वा सुगन्धतैलिकैः आहारं ब्राह्मणे दत्त्वा दक्षिणां स्वर्णभूषणं तथा आरम्भकर्तास्मात् सर्वं प्राप्नोति मानवः शताव्रतं सहस्रं च यः पठेद् वैष्णवो जनः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात् यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति व्यवहारेण च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्पादे भूतयच्छाद्या नश्यन्ति नात्र संशयः श्रीगोपालो महादेवी वसेत् तस्य गृहे सदा गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितं श्रीसम्बोधतन्त्रे पार्वती सुरसंवादे गोपाल सहस्रनाम स्तोत्रं परब्रह्म परमेश्वर अर्पणमस्तु।